ॐ भद्रं कर्णे देवाः भद्रं पश्ये पश्येमाक्षभिर्यजत्राः स्थिरैरङ्गैस्तुष्टुवागुंसस्तनोभिः विषेमदेवहितं यदायुः स्वस्ति नगिन्द्रो वृद्धश्रवाः स्वस्ति नः पूषा विश्ववेदाः स्वस्ति नस्तार्क्ष्यो अरिष्टनेमिः स्वस्ति नो बृहस्पतिर्ददातु ॐ शान्ति शान्तिः ॐमित्येतदक्षरमिदं शान्ति सर्वं तस्योपव्याख्यानं भूतं भवद्भविष्यदिति सर्वमोङ्कार एव यच्चन्यत्रिकालातीतं तदप्योङ्कार एव सर्वं ह्येतद्ब्रह्मा अयमात्मा ब्रह्मा सोऽयमात्मा चतुष्पात् जागरितस्तानो बहिःप्रज्ञः सप्ताङ्ग एकोनविंशतिमुखस्थूलभुग्वैश्वानरः प्रथमः पादः स्वप्नस्तानोऽन्तःप्रज्ञः सप्ताङ्ग एकोनविंशतिमुखः प्रविविक्तभुक्तैजसोऽद्वितीयः पादः यत्र सुप्तो न कञ्चन कामं कामयते न कञ्चन स्वप्नं पश्यति तत् सुषुप्तं सुषुप्तस्तान एकीभूतः प्रज्ञानगन एव आनन्दमयोह्यानन्दभुक्चेतोमुखः प्राज्ञस्तृतीयः पादः एष सर्वेश्वरगेश सर्वज्ञगेशोऽन्तर्याम्येष योन्यः सर्वस्य प्रभवाप्यगौ हि भूतानाम् प्रज्ञं न बहिः प्रज्ञं नो भयतः प्रज्ञं न प्रज्ञानगनं न प्रज्ञं नाप्रज्ञम् अदृष्टमव्यवहार्यमग्राह्यमलक्षणमचिन्त्यमव्यपदेशमैकात्म्यप्रत्ययसारम् प्रपञ्चोपशमं शान्तं शिवमद्वैतं चतुर्थं मन्यन्ते स आत्मा स विज्ञेयः सोऽयमात्माद्यक्षरमोङ्कारोदिमात्रं पादा मात्रा मात्राश्च पादा अकार उकारो मकार इति जागरितस्तानो वैश्वानरोऽकारः प्रथमामात्राप्तेरादिमत्त्वाद्वाप्नोति ह वै सर्वान् कामानादिश्च भवति य एवं वेद स्वप्नस्तानस्तैजस उकारोऽद्वितीयामात्रोत्कर्षादुभगत्वाद्वोत्कर्षति ह वै ज्ञानसन्ततिं समानश्च भवति नास्याब्रह्मवित्कुले भवति य एवं वेद सुषुप्तस्थानः प्राज्ञोमकारस्तृतीयामात्रामितेरपीतेर्वामिनोति हवागिदं सर्वमपीतिश्च भवति य एवं वेद अमात्रश्चतुर्थोऽव्यवहार्यः प्रपञ्चोपशमः द्वैत एवमोङ्कार आत्मैव संविशत्यात्मनात्मानं य एवं वेद ॐ भद्रं कर्णे देवाः भद्रं पश्येमाक्षभिर्यजत्राः स्थिरैरङ्गैस्तुष्टुवागुंसस्तनोभिः विषेमदेवहितं यदायुः स्वस्ति नगिन्द्रो वृद्धश्रवाः स्वस्ति नः पूषा विश्ववेदाः स्वस्ति नस्तार्क्ष्यो अरिष्टनेमिः स्वस्ति नो बृहस्पतिर्ददातु ॐ शान्तिः शान्तिः शान्तिः